सहस्रपुरुषः सहस्राक्षः सहस्रपात् सबो विश्वं सर्वं वाचहस्तारतङ्गुलम् ॐ त्रिपादोर्ध्वपुरुषः पादोऽस्येहा भवत् पुनः ततो विष्णुचक्रं कामस्थानासने अभि ततो विराडजायत विराजो अधिपूरुषः सजातो अत्यादित्यत्पश्चादपो मे मतो पुरः ॐ शान्तिः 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 नीलाचलनिवासाय नित्याय परमात्मने बलभद्रं सुभद्राभ्यां जगन्नाथाय ते नमः सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसारुहेक्षणं संहारवक्षाय ते नमः नीलाचलनिवासाय जगन्नाथाय ते नमः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु